भगवते वासुदेवाय। श्रीशुक उवाच भरतस्यात्मजः सुमतिर्नामाभिहितोऽयमुहवाव केचित्पाखण्डिन ऋषभपदवीमनुवर्तमानञ्चानार्या अवेदसमां नातान् देवतां स्वमनीषया पापीयस्या कलौ कल्पयिष्यन्ति। तस्माद्वृद्धसेनायान् देवताजिन्नाम पुत्रोऽभवत् अथासुर्यान् तत्तनयो देवद्युम्नस्ततो धेनुमत्यां सुतः परमेष्ठी तस्य सुवर्चलायां प्रतीह उपजातः। य आत्मविद्यामाख्याय स्वयं संशुद्धो महापुरुषमनुसस्मार प्रतीहात् सुवर्चलायां प्रतिहर्त्रादयस्त्रय आसन्निज्याकोविदाः सूनवः प्रतिहर्तुस्तुत्यामजभूमानावजनिषाताम् भूम्न ऋषिकुल्यायामुद्गीतस्ततः प्रस्तावो देवकुल्यायाम् प्रस्तावान्नियुत्सायां हृदयज आसीद्विभुर्विभोरत्याञ्च पृथुषेणस्तस्मान्नक्त आकूत्याञ्जज्ञे नक्ताद्रुतिपुत्रो गजो राजर्षिप्रवर उदारश्रवा अजायत। साक्षाद्भगवतो विष्णोर्जगद्रिरक्षिषया गृहीतसत्त्वस्य कलात्मवत्वादिलक्षणेन महापुरुषतां प्राप्तः। स वै स्वधर्मेण प्रजापालनपोषणप्रीणनोपलालनानुशासनलक्षणेनेज्यादिना च भगवति महापुरुषे परावरे ब्रह्मणि सर्वात्मनार्पितपरमार्थलक्षणेन ब्रह्मविच्चरणानुसेवयापादितभगवद्भक्तियोगेन चाभीक्ष्णशः परिभावितातिशुद्धमतिरुपरतानात्म्य आत्मनि स्वयमुपलभ्यमानब्रह्मात्मानुभवोऽपि निरभिमान एवावनिमजूगुपत्। तस्येमां गाथां पाण्डवेयपुराविद उपगायन्ति। गजन्नृपः कः प्रतियाति कर्मभिर्यज्वाभिमानी बहुविद्धर्मगोप्ता समागतः श्रीः सदसस्पतिः सतां सत्सेवकोऽन्यो भगवत्कलामृते यमभ्यषिञ्चन् परयामुदा सतीः सत्याशिषो दक्षकन्याः सरिद्भिः यस्य प्रजानान् दुदुहे धराशिषो निराशिषो गुणवत्सस्नुतोधाः छन्दांस्य कामस्य च यस्य कामान् दुदुहुराजह्रुरथो बलिनृपाः प्रत्यञ्चिता युधिधर्मेण विप्राजदाशिषां षष्ठमं शम्परेत्या यस्याध्वरे भगवानध्वरात्मा मघोनिमाद्यत्युरुसोमपीठे श्रद्धा विशुद्धाचलभक्तियोगसमर्पितेज्याफलमाजहार यत्प्रीणनाद्बर्हिषि देवतिर्यङ्मनुष्यवीरुतृणमाविरिञ्चात् प्रीयेत सद्यः सह विश्वजीवः प्रीतः स्वयं प्रीतिमगाद्गयस्य गयाद्गयन्त्यां चित्ररथः सुगतिरवरोधन इति त्रयः पुत्राः बभूवुश्चित्ररथादूर्णायां सम्राडजनिष्ठा तत उत्कलायां मरीचिर्मरीचेर्बिन्दुमत्यां बिन्दुमानुदपद्यत तस्मात् सरघायां मधुर्नामाभवन्मधोः सुमनसि वीरव्रतस्ततो भोजायां मन्थुप्रमन्थु जज्ञाते
मन्थोः सत्यायां भौवनस्ततो दूषणायां त्वष्टाजनिष्टस्त्वष्टुर्विरोचनायां विरजो विरजस्य शतजित्प्रवरं पुत्रशतं कन्या च विषूच्यां किल जातम्। तत्रायं श्लोकः प्रय्यव्रतं वंशमिमं विरजश्चरमोद्भवः अकरोदत्यलं कीर्त्या विष्णुः सुरगणै यथा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतवंशानुकीर्तनं नाम पञ्चदशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।